विनायक रामकृष्ण वराहपदरायस्य नमो नमः। ॐ श्री गणेशाय नमः। ॐ श्री परमात्मने नमः। ॐ गुरुब्रह्मा गुरुविष्णु गुरुदेव महेश्वरो गुरु साक्षात् परं ब्रह्मं तस्मै श्री गुरवे नमः। अतुलितबलधामं हेमशैलावदेहं धनुजवनकृशानुं ज्ञानिनाम् अग्रगण्यं सकलगुणनिधानं वानराणां मधीशं रघुपतिप्रियभक्तं वातजातं नमामि। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। अहम मृडहम आनंदप्रधानहम सर्व दर्शकेभ्यो नमो नमः करोमि। अद्य श्रीमद् भागवतस्य श्रवणेन कः लाभः भवति इदं विषये किञ्चित् कथनार्थम् अभिप्रायः करोमि। पुनरापि कथयामि, भागवत श्रवणेन कः लाभः भवति। भागवत श्रवणेन अनेकादि लाभाः सन्ति। तेषु किञ्चित् कथनार्थम् अभिप्रायः करोमि। एकदा महर्षि नारदः अत्र तत्र सर्वत्र भ्रमित्वा तस्य मने तस्य हृदये शान्ति मा सञ्चारितः। सः यदा आकाशमार्गे भ्रमत अस्मिन् तदा सः आकाशात् पृथिवीपरि तस्य चक्षुः पतितः। अस्मिन् समये भक्ति देवी
जमुना कूले तस्याः पुत्रो समीपे वसित्वा क्रन्दनरते भक्तिदेवी क्रन्दनरते आसीत्। तत्र नारदः आगतः। नारदः अति भक्ति भाव सहकारे पृच्छते, माते किमर्थं भवतः क्रन्दनरतः? इदं श्रुत्वा भक्तिदेवी मुनिवरं दृष्ट्वा प्रणिपातः अकरोत्। ततः भक्तिदेवी वदति, एषो मम पुत्रो ज्ञानः वैराग्यः जराग्रस्तः तो जराग्रस्तः अहम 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 द्राविड़ देशे जन्मित्वा कर्नाटके वृद्धिः भवति, वृद्धिः भवामि। महाराष्ट्रे विविध सम्माने सम्मानिता अस्मि, परन्तु गुजराते जरा आक्रमणं करोति। ततः घोरकलिकालस्य फलेन विधर्मे जनाः अस्मान्नः इदम् अवस्था कुर्वन्ति। फलेन मम पुत्रो ज्ञानः वैराग्यः पुत्रद्वयस्य अवस्था भवतः। फलेन अहम भक्ति देवी क्रन्दन करोमि। एतच्छ्रुत्वा नारदः पुनः वदति, देवी भवतः पूर्ण युवती आसीत्, परन्तु पुत्रो किमर्थं जराग्रस्तः आसीत्? भक्तिदेवी वदति, अहम् अत्र वृन्दावनं भूमिपरि यदा स्पर्शः करोमि तदा मम पूर्ण युवतीवस्था पुनः प्राप्तः करोमि, परन्तु मम पुत्रो
पुरावस्था मा पुनः प्राप्नोति पुनः पुनः किमर्थं भक्तिदेवी पुनः पृच्छति किमर्थं मम पुत्रो पुरावस्था जवानावस्था प्राप्नोति एषः उपायः वदतु। नारदः किञ्चित् समयं स्थिर भवित्वा चिन्तामग्न कृत्वा वदति यदि श्रीमद्भागवत सप्ताह पारायणं श्रवणं करोतु ततः पुनः यौवनावस्था पुत्रो प्राप्नोति। ततः नारदस्य कथनेन नारदः भक्तिदेवी ज्ञान वैराग्य ते सर्वे सनकादि समीपं गच्छन्ति। सनकादि मुनिः माध्यमेन सप्ताह पारायणं प्रारम्भः भवति। ते सर्वे भक्ति भाव भक्ति मनोयोग सहकारे श्रवणं कुर्वन्ति। परिशेषे ज्ञान वैराग्य पुत्रो भक्ति भक्त्याः भक्ति देव्याः ज्ञान वैराग्य पुत्रो ज्ञानः प्रथमपुत्रः द्वितीयपुत्रः वैराग्यः स्वयं पूर्वावस्था अर्थात संपूर्ण यौवन अवस्था प्राप्तिः भवति। ततः तत्र एक चमत्कारिता भवति। पुत्रो एतादृश यौवनावस्था पुत्रद्वयस्य एतादृश यौवनावस्था दृष्ट्वा भक्तिदेवी विमोहित भवित्वा सर्वसम्मुखे अकस्मात् भक्तिदेवी श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। इदं मंत्र जपित्वा धराधामे प्रचार
प्रसारः अकरोत् भक्तिदेवी। ततः ततः भगवत् पारायणस्य सप्ताहव्यापी पठनं प्रचलनं भवति। ततः वयं सर्वे इदं पठनीयं। पुनश्चापि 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 धुन्धुकारी एकः महापापी आसीत्। सः वेश्यावृत्ति अकरोत्। सः विलास व्यसने सदैव तत्परः आसीत्। एकदा तस्य समीपे बहवः धनरत्नादि आसीत्। एतानि दृष्ट्वा किञ्चित् वेश्यानारीगणाः तं हत्या कृत्वा चिन्ता कुर्वन्ति। तथास्तु भवति अपि। तस्य हृदये अर्थात् धुन्धुकारी हृदये उष्म दाग कृत्वा तं हत्या कुर्वन्ति। ततः धुन्धुकारी प्रतात्मा भवति। ततः सः अत्र तत्र सर्वत्र प्रतात्मा भवित्वा गमनं करोति। ततः तस्य मा मुक्तिः भवति। तस्य एकः गोकर्णः नामक अग्रजः आसीत्। तस्य परामर्शक्रमे अर्थात् गोकर्णस्य परामर्शक्रमे धुन्धुकारी सप्त दिनाः व्यापी दिवसाः व्यापी सप्ताह पारायणं मनोयोग सहकारे श्रवणं करोति। सप्त दिवसाः व्यापी गोकर्णः श्रीमद्भागवत पठनं करोति। तत्र अनेकाः दर्शकाः अनेकाः भक्ताः श्रवणं कुर्वन्ति। तेषु एकः प्रतात्मा धुन्धुकारी आसीत्। प्रतात्मा धुन्धुकारी तत्र आगच्छ बम्बुवृक्षे
बम्बुवृक्षे सप्त छिद्राः सन्ति। निम्नप्रदेशे स्थित्वा छिद्रं प्रविश्य कृत्वा तत्र मनोयोगसहकारे सप्तदिनव्यापी सप्ताहपारायणं श्रवणं करोति। यदा यदा सप्ताह पारायण समापन भवति तदा वैकुण्ठात् एक विमानम् अत्र आगच्छ च विमानोपरि प्रेतात्मा धुन्धुकारे प्रविश्य कृत्वा अर्थात तस्य सप्तदिनव्यापी सप्ताहपारायणं श्रवणं फलेन तस्य प्रेतात्मा मुक्तिः भवति। फलतः सः विमानोपरि प्रविश्य कृत्वा उपवेश्य भवित्वा सः वैकुण्ठपुरं गमनं करोति। यदा वैकुण्ठपुरं गमनं समये गोकर्णः अनुजं पृच्छति, भ्राता भवतः प्रेतात्मात् मुक्तिः भवति, पुनश्चापि भवतः वैकुण्ठं गमनं करणार्थं सुयोगः लाभः करोति, एषः किमर्थः सम्भवः? तत्र सः वदति, अहं मनोजगसहकारे श्रवणं करोमि, श्रवणम् अकरम्, श्रवणम् अभवम्, अतः अहं वैकुण्ठं गमनं करणार्थं पथं लब्धामि। ततः सः वैकुण्ठपुरं गमनम् अकरोत्। अतः वयं सर्वे श्रीमद्भागवत पठनं करणीयम्। पुनः भागवत पठनेन अनेकाः लाभाः सन्ति। तेषु पुनः कथयामि। भिद्यते हृदयग्रन्थि छिद्यन्ते सर्वसंशयाः, क्षीयन्ते तस्य कर्माणि सप्ताह श्रवणे कृते। पुनरापि कथयामि। भिद्यते हृदयग्रन्थि छिद्यन्ते सर्वसंशयाः, क्षीयन्ते तस्य कर्माणि सप्ताह श्रवणे कृते। अर्थात 7 दिवसाः व्यापी श्रीमद्भागवत श्रवणेन अनेकाः लाभाः सन्ति। तेषु प्रथमतः भिद्यते हृदय ग्रंथि, अर्थात
मानवस्य हृदयस्य ग्रन्थाः विमोचनं भवन्ति, मुक्तिः भवन्ति। द्वितीयतः छिद्यन्ते सर्वसंशयाः, अर्थात मानवस्य हृदये मानवस्य हृदयस्य सर्वसंशयाः, संशय अर्थात आशंकाः दूरीकरणं भवन्ति। प्रथमतः हृदयस्य ग्रन्थि अर्थात छिद्रः मुक्तः भवति। पुनश्चापि हृदयस्य आशंकाः संशयाः दूरीकरणं भवन्ति। तृतीयतः क्षीयन्ते चस्य कर्माणि, अर्थात कर्माणि बन्धनानि ह्रासः भवति। ह्रास अर्थात कर्माणि अर्थात क्षीयन्ते चस्य कर्माणि कर्म बन्धनानि ह्रासः भवति। सप्ताह श्रवणे कृते, अर्थात सप्ताह पारायण सप्ताह श्रवण माध्यमेन श्रीमद् भागवत श्रवण माध्यमेन मनुष्यस्य हृदयस्य छिद्रः विमुक्तः भवति। हृदयस्य सर्व शङ्काः सर्व आशंकाः दूरीकरणं भवन्ति। पुनश्चापि विविध कार्याणि ह्रासः भवन्ति। पुनश्च अस्थिस्तम्भं स्नायुबन्धं मांसोषणीतलेपितं चर्माबन्धनं दुर्गन्धं पात्रं मूत्रोपरिसोयः। पुनरापि पठामि। अस्थिस्तम्भं स्नायुबन्धं मांसोषणीतलेपितं चर्माबन्धनं दुर्गन्धं पात्रं मूत्रोपरिसयोः। अर्थात अस्मिन् शरीरे के सन्ति? अस्मिन् शरीरः किमर्थः? अस्मिन् शरीरे के सन्ति? अस्थिं स्तम्भं स्नायुबन्धं मांसोषणीतलेपितं चर्माबन्धनं दुर्गन्धं पात्रं मूत्रोपरिसयः। अर्थात शरीरः अस्थिपुञ्जः अस्थिपुञ्ज हि शरीरस्य आधारः। किम्? अस्थिस्तम्भं स्नायुबन्धम्, अर्थात एषः शरीरः अस्थिपुञ्जमाध्यमेन आबद्धः। शरीरस्य आधारः अस्थिस्तम्भः। पुनश्च अस्य शरीरे असंख्य नाडी प्रवाहिता भवन्ति। पुनश्चापि शिराप्रशिरादि अत्र शरीरे तिष्ठन्ति, विराजमानं कुर्वन्ति। अतः अस्थिपुञ्ज शरीरस्य आधारः च असंख्य नाडी अस्य शिरा प्रशिराः ते शिरा प्रशिरा माध्यमेन आबद्धाः। चर्माबन्धनं दुर्गन्धं पात्रं मूत्रोपरिसोयः। अर्थात अयं शरीरे असंख्य मांसपेशी शोणितम् अर्थात रुधिरं रक्तं सन्ति।
एषः मांस शोणित लेपितम अर्थात इस शरीर उपरि इस शरीर मध्ये मांसादि रक्तादि सन्ति मांस रक्तादि परि लेपितं चर्म आबद्धः भवति चर्म चर्म त्वक् चर्म आबद्धः भवति पुनश्चापि अस्य शरीरे मूत्रादि दुर्गन्धाः सन्ति मूत्रादि दुर्गन्धाः सन्ति मूत्रादि दुर्गन्धाः सन्ति पुଣି पुनः अस्य शरीरे विभिन्न रोगाः विराजमानं कुर्वन्ति अतः शरीर मा स्थायी भवति शरीर जन्म मात्रे मृत्यु सुनिश्चितः भवति अतः शरीरं प्रति मा लभः करणीयम् जदि एहाकु आमे ओडियारे बुझिबा आम शरीरटी रक्त मांसरे गढ़ा आम शरीर भितरे रक्त मांस अच्छी अनेक स्नायु अच्छी एवं ए शरीर मध्यरे दुर्गंध रे परिपूर्ण विभिन्न मूत्रादि अच्छी एवं एगुड़िक सब भितरे थिबारु आमको भल देखा जाउछि एहार उपरे चर्म द्वारा आबद्ध होइछि एणु आमे एही शरीर को आमे लभ करिबा उचित नुह जन्म मात्रे मृत्यु सुनिश्चित मृत्यु दिने ना दिने हेबो तेणु ए शरीर को आमे लभ न करी श्रीमद् भागवत दैनिक किछि ना किछि आमे पठन करिबा उचित फलरे आम मानकर आम्भे माने सत्मार्ग आश्रित हेबा सह आम्भ मानकर मन स्थिर रहिबा सह आम्भे माने निश्चित भाव मुक्ति पाई परिबा एणु आमे श्रीमद् भागवत पठन करिबा उचित सदैव ईश्वरन प्रति भक्ति करिबा उचित अतः श्रीमद् भागवत पाठनीय धन्यवाद वंदे जगन्नाथम वंदे सर्वजनेभ्यो नमो नमः।